यादवेदो ममावः तां ममावः यादवेदो लक्ष्मीर्मणपकामिनीं यस्यां हिरण्यं वन्दे गङ्गामश्वं अश्वपूर्वामृधनद्यां हस्तिनादप्रबोधिनीं श्रियं देवीर्वट्वये श्रीर्मा देवीर्दशतां तां सोऽस्मितां हिरण्यप्रकारामार्द्राङ्गुलं दीर्घतां कल्पयन्तीं अग्निस्थिरां वर्तवर्णान्तां भवपक्वये श्रियं चन्द्रां प्रभासां यशसाध्वनन्तीं श्रियं लोके देवस्यां द्वारां तामद्यै देवस्यामद्यस्तेभिरेणानादामुनानि आदित्यवर्णोतो जायवनकुलस्वक्षो देवः तस्य फलाङ्गभुरागुन्तभावान्तायास्वाध्या लक्ष्मो उभयवान् देवराजनिरशनासः आदभूतोऽस्मिनाशयत्निकेतेर्विधातवे क्षुप्यवासावरान्निरष्टलक्ष्मो नमस्यामि अभूतमनविदर्जासकां विदोगुणात् यन्त्रद्वारां कौशेः ईश्वरेगमरुद्रहानादागभवश्वयेष्यं दिव्यश्री गन्धान् आयन्ते परायणे पुरावहं दुष्पुरोः अग्रामसमानान्तरादर्शां नित्यपुष्टाङ्करेष्मीः ईश्वरेगं सर्वभूतानां तामेवोपश्वयेष्यं भवति रक्षान्धारवायो हत्सानक्षत्रवद्भवत्यं विष्णुभूतश्रितमग्रवीरम् इन्द्रस्तोमे